दुरिद क्षेद्वार श्री परमेश्वर परमेश्वरी तीर्थस्थं तदेव लग्नं सुदीनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेदे गौरीपदेदे अंग्रेगं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्तत्वम् आदौ महागणपति प्रार्थनापूर्वकम् अद्य पूर्वोक्त नियममुन सकल विशेषेण विशिष्टायाम् अस्यां नवम्यां शुभदिनो वासरः वासरस्तु भृगुवासरयुक्तायाम् अपवर्यनक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकर्णम् एवं गुण सकल विशेषेण वशिष्ठायाम् अस्यां दशम्यां पुण्यतिथौ शिवगोत्रोद्भवस्य साचिन् सुरेश कुमार नामधेयस्य यजमानस्य नक्षत्र सविता नक्षत्रे कुम्भरासौ जातस्य संगो नामधेयस्य श्रवण नक्षत्रे ध्रुवासौ जातायाः बालाजी नामधेयस्य आशेषा नक्षत्रे अनुरासौ जातस्य बालाजी नामधेयस्य आवयोः सकुटुम्बयोः क्षेमस्थैर्य धैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् आयुष्मत् सत्सन्तान समृद्ध्यर्थं सकलदेवता स्वरूपिण्याः श्रीभुवनेश्वर्याः पराभट्टारिकायाः प्रसाद सिद्ध्यर्थम् अस्माकं सकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् इष्टकाम्यात् सिद्ध्यर्थं कुलदेवता प्रसाद सिद्ध्यर्थं सकलदेवता स्वरूपिण्याः श्रीभुवनेश्वर्याः चरणारविन्दयोः ध्यान आवाहनादि षोडश उपचारैः पूजां कर्म करिष्ये ओं देवदेवी महादेवी शुभं भवतु मे सदा यावत् पूजा समाप्ता स्यात् तावत् प्रज्वलं तदं देवदुर्गा परमेश्वर्यै देवदुर्गा परमेश्वर्यै नमः स्वामी ओं शान्तं शान्तं तपोनिष्ठं शान्तानन्दयतीश्वरं नमामि मुनिश्रेष्ठम् अवधूतमहर्निशं सर्वदेवकृतावासं सर्वलोकनमस्कृतं कृपावतारं लोकेस्याः यवदूतं समाश्रये शान्तानन्द सद्गुरुं ध्यायामि आवाहयामि सर्वदेवता स्वरूपिणी श्रीचक्र महामुनिं ध्यायामि आवाहयामि सर्वदेवता बालदुर्गेटां तुङ्गभुजां नेत्रयुक्तां स्वेनमुखीं वरदां सवासा भीतिकरां प्रभजे भुवनेश्वरीं सकलदेवता स्वरूपिणी श्रीभुवनेश्वरी पराभट्टारिकां ध्यायामि आवाहयामि आसनाद्वदारां नमस्कयामि गन्धाद्वदारां नमस्कयामि पुष्पाद्वदारां नमस्कयामि पुष्पैः सम्पूजयामि ओम ह्रीं शान्ताय नमः ओम ह्रीं शान्ताय नमः ओम ह्रीं नमोनिष्ठाय नमः ओम ह्रीं शान्तानन्द सद्गुरवे नमः ओम ह्रीं नमः ओम अवधूताय नमः ओम सर्वदेव कृतावासाय नमः ओम सर्वलोक नमस्कृताय नमः ओम कृपावताराय नमः ओम यतीश्वराय नमः ओम दयामूर्तये नमः ओम भक्तानाम् अनुग्रहमूर्तये नमः ओम भक्तरक्षकाय नमः ओम भक्तानां सन्मार्गदर्शिने नमः ओम ज्ञानेन्द्रियाय नमः ओम गुणग्रावाय नमः ओम रजकल्पिताय नमः ओम गिरिमण्डलपरिवृताय नमः ओम श्रीवेदप्रियाय नमः ओम नमसारपुर्यां भुवनेश्वरी प्रतिष्ठापकाय नमः जडालङ्कृतव्याय नमः वेद्यकर्मगतोत्साहाय नमः ज्ञानिने नमः परमशान्ताय नमः लोकेश्वराय नमः सिद्धेश्वराय नमः लिंगेश्वराय नमः भूतेश्वराय नमः ज्योतिस्वरूपाय नमः श्रीमद्गुरु शान्तानन्द परब्रह्मणे नमो नमः महामहाराज्ञी नमः महामहाशक्ति नमः महामहागुप्ताय नमः महामहागुप्ताय नमः महामानन्दाय नमः
ओम ह्रीं नवान्नमनुस्तुतायै नमः ओम ह्रीं वाग्बीजस्वरूपिण्यै नमः ओम ह्रीं कामबीजनिधयायै नमः ओम ह्रीं बिन्दुनाथस्वरूपिण्यै नमः ओम ह्रीं षोडशपत्रनिलयायै नमः ओम ह्रीं त्रिकोणमध्यनिलयायै नमः ओम ह्रीं रुद्रत्रयस्वरूपिण्यै नमः ओम ह्रीं मङ्गलगणेशजनन्यै नमः ओम ह्रीं सनकादिमुनिस्तुत्यायै नमः ओम ह्रीं साम्बीस्वरूपिण्यै नमः ओम ह्रीं चिदम्बरशरीरिण्यै नमः ओम ह्रीं वैद्यनाथगृहिण्यै नमः ओम ह्रीं एकाम्बरशरीरिण्यै नमः ओम ह्रीं कमलालयवासिन्यै नमः ओम ह्रीं पाण्ड्यराजसुतायै नमः ओम ह्रीं मार्गण्डेयवनप्रदायै नमः ओम ह्रीं पुण्डरीकपुराधीशायै नमः ओम ह्रीं बिल्ववनप्रियायै नमः ओम ह्रीं शिवताण्डवसाक्षिण्यै नमः ओम ह्रीं शिवप्रसादसम्पन्नायै नमः ओम ह्रीं शिवशैलकुमारिकायै नमः ओम ह्रीं शिवानन्दरसातलायै नमः ओम ह्रीं शिवानन्दपुरवासिन्यै नमः ओम ह्रीं शिवसाम्राज्यदायिन्यै नमः ओम ह्रीं शिवानन्दरसादारायै नमः ओम ह्रीं शिवगौर्यै नमः ओम ह्रीं शिवभोगदायै नमः ओम ह्रीं ब्रह्मभूषितायै नमः ओम ह्रीं दिव्यसुन्दर्यै नमः ओम ह्रीं पद्मवासिन्यै नमः ओम ह्रीं वेदस्वरूपायै नमः ओम ह्रीं कुमारजनन्यै नमः ओम ह्रीं बिन्दुस्वरूपिण्यै नमः ओम ह्रीं शरणागतरक्षणायै नमः ओम ह्रीं अनुग्रहप्रदायै नमः ओम ह्रीं चन्द्रलेखाविभूषितायै नमः ओम ह्रीं सदालोकवसङ्गत्यै नमः ओम ह्रीं सुरासुरनमस्कृतायै नमः ओम ह्रीं मूलाधारगतायै नमः ओम ह्रीं सुषुम्नापारमध्यगायै नमः ओम ह्रीं चतुर्वर्गबलप्रदायै नमः ओम ह्रीं आत्मारामायै नमः ओम ह्रीं पञ्चदशाक्षर्यै नमः ओम ह्रीं मणिपूरकसुन्दरायै नमः ओम ह्रीं आधारशक्तिरूपिण्यै नमः ओम ह्रीं आत्मजनरक्षिण्यै नमः ओम ह्रीं आर्यगणस्तुतायै नमः ओम ह्रीं आर्यावर्तनिवासिन्यै नमः ओम ह्रीं आद्यन्तशिवरूपायै नमः ओम ह्रीं आदिजन्मप्रकाशायै नमः ओम ह्रीं श्रीविद्यामन्त्ररूपायै नमः ओम ह्रीं चतुर्वेदान्तवेद्यायै नमः ओम ह्रीं श्यामलावीरवासायै नमः ओम ह्रीं महामायास्वरूपायै नमः ओम ह्रीं रत्नवन्द्रवासायै नमः ओम ह्रीं मल्लिकाधामभूषायै नमः ओम ह्रीं मन्दाकिनीस्वरूपायै नमः ओम ह्रीं औदिकाबलहारायै नमः ओम ह्रीं शिवमामलस्थितायै नमः ओम ह्रीं गजासुरपालिन्यै नमः ओम ह्रीं संसाररोगनाशिन्यै नमः ओम ह्रीं वीणागानप्रवीणायै नमः ओम ह्रीं गोणत्रयनिविशायै नमः ओम ह्रीं मूलमन्त्रस्वरूपायै नमः ओम ह्रीं चिदग्निभूतदेहायै नमः ओम ह्रीं शिवशक्त्यैकहेशायै नमः ओम ह्रीं शास्त्रेश्वर्यसुखदायै नमः ओम ह्रीं तुषारगिरिनिवासिन्यै नमः ओम ह्रीं शिवमानसहंसिन्यै नमः ओम ह्रीं स्वर्णदारङ्गशोभितायै नमः ओम ह्रीं कालिमीबीजरचनायै नमः ओम ह्रीं शङ्खग्रीवायै नमः ओम ह्रीं बलभद्रोदरायै नमः ओम ह्रीं हेमभूषितविग्रहायै नमः ओम ह्रीं सौन्दर्यगुणसंयुक्तायै नमः ओम ह्रीं जलान्द्रमहावीरायै नमः ओम ह्रीं पूर्णगिरिपीठवासिन्यै नमः ओम ह्रीं चतुष्षष्टिकलात्मिकायै नमः ओम ह्रीं सर्वदोषविनाशिन्यै नमः ओम ह्रीं मन्दस्मितमुखामुद्रायै नमः ओम ह्रीं कल्याणनिलयायै नमः ओम ह्रीं शुभलक्षणसम्पन्नायै नमः ओम ह्रीं शुभसौभाग्यनिलयायै नमः ओम ह्रीं दक्षाननविनाशिन्यै नमः ओम ह्रीं सदाशिवकुटुम्बिन्यै नमः ओम ह्रीं सच्चिदानन्दरक्षणायै नमः ओम ह्रीं चन्द्रमण्डलवासिन्यै नमः ओम ह्रीं कलवासिन्यै नमः ओम ह्रीं तुलितामहायै नमः ओम ह्रीं सर्वस्वतन्त्रायै नमः ओम ह्रीं मदङ्गकुलभूषणायै नमः ओम ह्रीं मदङ्गमुनिसम्पूज्यायै नमः ओम ह्रीं कनमारण्यनिलयायै नमः ओम ह्रीं कामकोटिपीठस्थायै
ॐ ह्रीं मनोवासानुगोचरायै नमः ॐ ह्रीं शरणागतरक्षिण्यै नमः ॐ ह्रीं ह्रींकारपीठस्थायै नमः ॐ ह्रीं ह्रींकारशान्तनिलयायै नमः ॐ ह्रीं सकलदेवतास्वरूपिणी श्रीभुवनेश्वरी परापटारिकायै नमः पूजां समर्पयामि सुगन्धं सुमनोहरम् आग्रेय सर्वदेवानां धूपोऽयं प्रेष्यतां सकलदेवतास्वरूपिणी श्रीभुवनेश्वरी परापटारिकायै नमः धूपमाग्रापयामि ॐ श्रीजस्वजातवेदो भक्तिर्मम वसो विश्ववैष्णवावगजीवनं चरितोऽधिरा मानोरं श्रीजातवेदो कामस्वमुदसंगतत् पवित्रदग्नादियत्यामा परिपादय सदेवदास्वरूपिणी श्रीभुवनेश्वरी पराभट्टारिकायै नमः धूपमाग्रापयामि दीपानन्तरम् आचमनीयं समर्पयामि सद्गुरुमूर्तये नमः फलसमूहानि एतत् सर्वमानि जगन्नद्वयं यथा भागं निवेदयामि नैवेद्यान्तरमात्रं निवेदयामि भूर्भुवस्वः पूगीवरसमायुक्तं नागवधेदलीलं कर्पूरदोषनिर्मुक्तं ताम्बूलं वैद्यतां मङ्गलताम्बूलं समर्पयामि समस्तोपचारान् समर्पयामि ओम भगवते बपस्वाये बपजाजाये भगवीर्यवाये भगमादिलाये भगरण्याये भगस्तिगाये भगदादमोषाये रेमस्ति मुक्तिमस्ति भगराय स्पोषाये राजा आस्तोदरासरूपिणी श्रीभुवनेश्वरी पराभट्टारिकायै नमः समस्तप्राप्तं सर्वमङ्गलप्राप्तत्वं कर्पूरज्योतिः रक्षान्दा